चरकसंहिता चिकित्सास्थानं 12. श्वयथुचिकित्सितम्। अथातः श्वयथुचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। भिषग्वरिष्ठं सुरसिद्धजुष्टं मुनीन्द्रमत्र्यात्मजमग्निवेशः महागदस्य श्वयथोर्यथावत् प्रकोपरूपप्रशमानपृच्छत्। तस्मै जगादागदवेदसिन्धुप्रवर्तनाद्रिप्रवरोत्रिजस्तान् वातादिभेदात् त्रिविधस्य सम्यङ् निजानिजैकाङ्गजसर्वजस्य। शुद्ध्या मया भक्तकृशाबलानां क्षाराम्लतीक्ष्णोष्णगुरूपसेवा दध्याममृच्छाकविरोधिदुष्टगरोपसृष्टान्ननिषेवणै च। अर्शांस्यचेष्टा न च देहशुद्धिर्मर्मोपघातो विषमा प्रसूतिः मिथ्योपचारः प्रतिकर्मणाय च निजस्य हेतुः श्वयथोः प्रदिष्टः। बाह्यास्त्वचो दूषयिताभिघातः काष्ठाश्मशस्त्राग्निविषाय साध्यैः आगन्तु हेतुः त्रिविधो निजश्च सर्वार्धगात्रावयवाश्रितत्वात्। बाह्याः सिरा प्राप्य यदा कफासृक्-पित्तानि सन्दूषयतीह वायुः तैर्बद्धमार्गः स तदा विसर्पन्नुत्सेधलिङ्गं श्वयथुं करोति। उरः स्थितैरूर्ध्वमधस्तु वायोः स्थानस्थितैर्मध्यगतैस्तु मध्ये सर्वाङ्गगः सर्वगतैः क्वचित् स्थैर्दोषैः क्वचित् स्याच्छ्वयथुस्तदाख्यः। ऊष्मा तथा स्याद्दवथुः सिराणामायाम इत्येव च पूर्वरूपम्। सर्वस्त्रिदोषोऽधिकदोषलिङ्गैस्तच्छब्दमभ्येति भिषग्जितै च। सगौरवं स्यादनवस्थितत्वं सोत्सेधमुष्माथ सिरातनुत्वम्। सलोमहर्षाङ्गविवर्णता च सामान्यलिङ्गं श्वयथोः प्रदिष्टम्। चलस्तनुस्त्वक्परुषोरुणोऽसितः प्रसुप्तिहर्षार्तियुतो निमित्ततः प्रशाम्यति प्रोन्नमति प्रपीडितो दिवाबली च श्वयथुः समीरणात्। मृदुः सगन्धोऽसितपीतरागवान् भ्रमज्वरस्वेदतृषा मदान्वितः य उष्यते स्पर्शरुगक्षिरागकृत् स पित्तशोथो भृशदाहपाकवान्। गुरुः स्थिरः पाण्डुररोचकान्वितः प्रसेकनिद्रावमिवह्निमान्द्यकृत् स कृच्छ्रजन्मप्रशमो निपीडितो न चोन्नमेद्रात्रिबली कफात्मकः। कृशस्य रोगैरबलस्य यो भवेदुपद्रवैर्वा वमिपूर्वकैर्युतः स हन्ति मर्मानुगतोऽथ राजिमान् परिस्रवेद्हीनबलस्य सर्वगः। अहीनमांसस्य य एकदोषजो नवो बलस्थस्य सुखः स साधने निदानदोषर्तु विपर्ययक्रमैरुपाचरेत्तं बलदोषकालवित्। अथामजल्लङ्घनपाचनक्रमैर्विशोधनैरुल्बणदोषमादितः शिरोगतं शीर्षविरेचनैरधो विरेचनैरूर्ध्वहरैस्तथोर्ध्वजम्। उपाचरेत् स्नेहभवं विरूक्षणैः प्रकल्पयेत् स्नेहविधिं च रूक्षजे विबद्धविट्के निलजे निरूहणं घृतन्तु पित्ता निलजे सतिक्तकम्। पयश्च मूर्च्छारतिदाहतर्षिते विशोधनीये तु समूत्रमिष्यते कफोत्थितं क्षारकटूष्णसंयुतैः समूत्रतक्रासवयुक्तिभिर्जयेत्। ग्राम्याब्जानूपं पिशितमबलं शुष्कशाकन्नवान्नं गौडं पिष्टान्नं दधितिलकृतं विज्जलं मध्यमम्लम्। धानावल्लूरं समशनमथो गुर्वसात्म्यं विदाहि स्वप्नैचारात्रौ श्वयथुगदवान् वर्जयेन्मैथुनै च। व्योषन्त्रिवृत्तिक्तकरोहिणी च सायोरजस्का त्रिफलारसेन
पीतं कफोत्थं शमयेत्तु शोभं गव्येन मूत्रेण हरितकी च। हरितकी नागरदेवदारु सुखाम्बुयुक्तं स पुनर्नवं वा। सर्वं पिबेत् त्रिष्वपि मूत्रयुक्तं स्नातश्च जीर्णे पयसान्नमद्यात्। पुनर्नवा नागरमुस्तकल्कान् प्रस्थेन धीरः पयसाक्षमात्रान्। मयूरकं मागधिकां समूलां सनागरां वा प्रपिबेत् सवाते। दन्ती त्रिवृत्र्यूषणचित्रकैर्वा पयः श्रुतं दोषहरं पिबेन्ना। द्विप्रस्थमात्रं तु फलार्धिकैस्तैरर्धावशिष्टं पवने सपित्ते। सशुण्ठिपीतद्रुरसं प्रयोज्यं श्यामोरुबुकोषणसाधितं वा। त्वग्दारुवर्षाभुमहौषधैर्वा गुडूचिका नागरदन्तिभिर्वा। सप्ताहमौष्ट्रं त्वथवापि मासं पयः पिबेद्भोजनवारिवर्जी। गव्यं समूत्रं महिषीपयो वा क्षीराशनो मूत्रमथो गवां वा। तक्रं पिबेद्वा गुरुभिन्नवर्चाः सव्योषसौवर्चलमाक्षिकं च। गुडाभयां वा गुडनागरं वा सदोषभिन्नामविबद्धवर्चाः। विड्वातसङ्गे पयसारसैर्वा प्राग्भक्तमद्यादुरुबूकतैलम्। स्रोतो विबन्धेऽग्निरुचिप्रणाशे मद्यान्यरिष्टांश्च पिबेत् सुजातान्। गण्डीरभल्लातकचित्रकांश्च व्योषं विडङ्गं बृहतीद्वयं च। द्विप्रस्थिकं गोमयपावकेन द्रोणे पचेत् कूर्चिकमस्तु नस्तु। त्रिभागशेषं च सुपूतशीतं द्रोणेन तत् प्राकृतमस्तुना च। सितोपलायाश्च शतेन युक्तं लिप्ते घटे चित्रकपिप्पलीनाम्। वैहायसे स्थापितमादशाहात् प्रयोजयंस्तद्विनिहन्ति शोफान्। भगन्धरार्षः कृमिकुष्ठमेहान् वैवर्ण्यकार्श्यानिलहिक्किनै च। इति गण्डीराद्यरिष्टः। काश्मर्यधात्री मरिचाभयाक्ष द्राक्षाफलानां च सपिप्पलीनां। शतं शतैर्जीर्णगुडात्तुलां च संक्षुद्य कुम्भे मधुना प्रलिप्ते। सप्ताहमुष्णे द्विगुणं तु शीते स्थितैर्जलद्रोणयुतं पिबेन्ना। शोफान् विबन्धान् कफवातजांश्च निहन्त्यरिष्टोऽष्टशतोऽग्निकृच्च। इति अष्टशतोरिष्टः। पुनर्नवे द्वे च बले सपाठे दन्तीं गुडूचीमथ चित्रकं च। निदिग्धिकां च त्रिपलानि पक्त्वा द्रोणावशेषे सलिले ततस्तं। पूत्वा रसं द्वे च गुडात् पुराणात् तुले मधुप्रस्थयुतं सुशीतं। मासं निदध्याद्घृतभाजनस्थं पल्लेयवानां परतस्तु मासात्। चूर्णीकृतैरर्धपलांशिकैस्तं पत्रत्वगेलामरिचाम्बुलोहैः। गन्धान्वितं क्षौद्रघृतप्रदिग्धे जीर्णे पिबेद्व्याधिबलं समीक्ष्य। हृत्पाण्डुरोगं श्वयथुं प्रवृद्धं प्लीहज्वरारोचकमेहगुल्मान्। भगन्धरं षड्जठराणि कासं श्वासङ्ग्रहण्यामयकुष्ठकण्डूः। शाखानिलं बद्धपुरीशतां च हिक्काङ्किलासं च हलीमकं च। क्षिप्रं जयेद्वर्णबलायुरोजस्तेजोन्वितो मांसरसान्नभोजी। इति पुनर्नवाद्यरिष्टः। फलत्रिकं दीप्यकचित्रकौ च सपिप्पलीलोहरजो विडङ्गम्। चूर्णीकृतं कौडविकं द्विरंशं क्षौद्रं पुराणस्य तुलाङ्गुडस्य। मासं निदध्याद्घृतभाजनस्थं यवेषु तानेव निहन्ति रोगान्। ये चार्षसां पाण्डुविकारिणां च प्रोक्ता हिताः शोभिषु तेऽप्यरिष्टाः।
इति त्रिफलाद्यरिष्टः। कृष्णा सपाठा गजपिप्पली च निदिग्धिका चित्रकनागरे च सपिप्पलीमूलरजन्यजाजी मुस्नै च चूर्णं सुखतोयपीतम् हन्यात्त्रिदोषै चिरजै च शोभं कल्कश्च भूनिम्बमहौषधस्य अयोरजस्त्र्यूषणयावशूकचूर्णै च पीतं त्रिफलारसेन क्षारद्वयं स्याल्लवणानि चत्वार्ययोरजो व्योषफलत्रिके च सपिप्पलीमूलविडङ्गसारं मुस्ताजमोदामरदारुबिल्वम् कलिङ्गकाश्चित्रकमूलपाठे यष्ट्याह्वयं सातिविषं पलांशं सहिङ्गुकर्षं त्वणुशुष्कचूर्णं द्रोणं तथा मूलकशुण्ठकानाम् स्याद्भस्मनस्तत्सलिलेन साध्यमालोड्य यावद्घनमप्रदग्धं स्यानन्ततः कोलसमान्तु मात्रां कृत्वा सुशुष्कां विधिनोपयुञ्जात् प्लीहोदरश्वित्रहलीमकार्षः पाण्ड्वामयारोचकशोषशोफान् विसूचिकागुल्मगराश्मरीश्च सश्वासकासाः प्रणुदेत्सकुष्ठाः इति क्षारगुडिका। प्रयोजयेदार्द्रकनागरं वा तुल्यं गुणेनार्धफलाभिवृद्ध्या मात्रापरं पञ्चफलानि मासं जीर्णे पयो यूषरसाश्च भक्तम् गुल्मोदरार्षः श्वयथु प्रमेहाय श्वासप्रतिश्यालसकाविपाकान् सकामलाशोषमनोविकारान् कासङ्कफै चैव जयेत्प्रयोगः रसस्तथैवार्द्रकनागरस्य पेयोऽथ जीर्णे पयसान्नमद्यात् जत्वश्मजै च त्रिफलारसेन हन्यात्त्रिदोषं श्वयथुं प्रसह्य इति शिलाजतुप्रयोगः। द्विपञ्चमूलस्य पचेत्कषाये कंसे भयानाय च शतङ्गुडस्य लेहे सुसिद्धेऽथ विनीयचूर्णं व्योषन् त्रिसौगन्ध्यमुषास्थिते च प्रस्थार्धमात्रं मधुनः सुशीते किञ्चिच्च चूर्णादपि यावशूकात् एकाभयां प्राश्य ततश्च लेहाच्छुक्तिं निहन्ति श्वयथुं प्रवृद्धम् श्वासज्वरारोचकमेहगुल्म प्लीहत्त्रिदोषोदरपाण्डुरोगान् कार्श्यामवातावसृगम्लपित्तवैवर्ण्यमूत्रानिलशुक्रदोषान् इति कंसहरीतकी। पटोलमूलामरदारुदन्ती त्रायन्ति पिप्पल्यभया विशालाः यष्ट्याह्वयन् तिक्तकरोहिणी च सचन्दनास्यान्निचुलानि दार्वी कर्षोन्मितैस्तैः क्वथितः कषायो घृतेन पेयः कुडवेन युक्तः विसर्पदाहज्वरसन्निपात तृष्णाविषाणि श्वयथुं च हन्ति सचित्रकं धान्ययवान्यजाजी सौवर्चलं त्र्यूषणवेतसाम्लं बिल्वात्फलं दाडिमयावशूकौ सपिप्पलीमूलमथापि चव्यम् पृष्ट्वाक्षमात्राणि जलाढकेन पक्त्वा घृतप्रस्थमथ प्रयुञ्जात् अर्षांसि गुल्मं श्वयथुं च कृच्छ्रन् निहन्ति वह्नि च करोति दीप्तम् पिबेद्घृतं वाष्टगुणाम्बसिद्धं सचित्रकक्षारमुदारवीर्यम् कल्याणकं वापि सपञ्चगव्यं तिक्तं महद्वाप्यथ तिक्तकं वा क्षीरं घटे चित्रककल्कलिप्ते दध्यागतं साधु विमथ्यतेन तज्जङ्घृतं चित्रकमूलगर्भं तक्रेण सिद्धं श्वयथुघ्नमग्र्यम् अर्षोतिसारानिलगुल्ममेहांश्चैतन्निहन्त्यग्निबलप्रदै च तक्रेण चाद्यात् सघृतेन तेन भोज्यानि सिद्धामथवा यवागूम् इति चित्रकघृतम् जीवन्त्यजाजी षटिपुष्कराह्वैः
सकारवीचित्रकबिल्वमध्यैः स यावशूकैर्बदरप्रमाणैर्वृक्षाम्लयुक्ता घृततैलभृष्टा अर्षोऽतिसारानिलगुल्मशोफ हृद्रोगमन्दाग्निहिता यवागुः या पञ्चकोलैर्विधिनैव तेन सिद्धा भवेत् सा च समातयैव कुलत्थयूषश्च सपिप्पलीको मौद्गश्च सत्र्यूषणयावशूकः रसस्तथा विष्किरजाङ्गलानां सकूर्मगोधाशिखिशल्लकानाम् सुवर्चलागृञ्जनकं पटोलं सवायसी मूलकवेत्रनिम्बम् शाकार्थिनां शाकमिति प्रशस्तं भोज्ये पुराणश्च यवः सशालिः आभ्यन्तरं भेषजमुक्तमेतद् बहिर्हितं यच्छृणु तद्यथावत् स्नेहान् प्रदेहान् परिषेचनानि स्वेदांश्च वातप्रबलस्य कुर्यात् शैलेयकुष्ठागुरुदारुकौन्ती त्वक्पद्मकैलाम्बुपलाशमुस्तैः प्रियङ्गुथौणेयकहेममांसी तालीशपत्रप्लवपत्रधान्यैः श्रीवेष्टकध्यामकपिप्पलीभिः स्पृक्कानखैश्चैव यथोपलाभं वातान्वितेऽभ्यङ्गमुशन्ति तैलं सिद्धं सुपिष्टैरपि च प्रदेहम् जलैश्च वासार्ककरैजशिग्रूकाश्मर्यपत्रार्जकजैश्च सिद्धैः स्विन्नो मृदूष्णैरवितप्ततोयैः स्नातश्च गन्धैरनुलेपनीयः सवेतसाः क्षीरवतान्द्रुमाणान् त्वचः समैजिष्ठलतामृणालाः सचन्दनाः पद्मकवालकौ च पैत्ते प्रदेहस्तु सतैलपाकः आक्तस्य तेनाम्बुरविप्रतप्तं सचन्दनं साभयपद्मकै च स्नाने हितं क्षीरवताङ्कषायः क्षीरोदकैश्चन्दनलेपनै च कफे तु कृष्णासिकतापुराणपिण्याकशिग्रुत्वगुमाप्रलेपः कुलत्थशुण्ठीजलमूत्रसेकश्चण्डागुरुभ्यामनुलेपनै च बिभीतकानां फलमध्यलेपः सर्वेषु दाहार्तिहरः प्रदिष्टः यष्ट्याह्वमुस्तैः सकपित्थपत्रैः सचन्दनैस्तत्पीडकासु लेपः रास्नावृषार्कत्रिफलाविडङ्गं शिग्रुत्वचो मूषिकपर्णिका च निम्बार्जकौ व्याघ्रनखः सदूर्वा सुवर्चला तिक्तकरोहिणी च सकाकमाची बृहती सकुष्ठा पुनर्नवा चित्रकनागरे च उन्मर्दनं शोभिषु मूत्रपिष्टं शस्तस्तथा मूलकतोयसेकः शोफास्तु गात्रावयवाश्रिताये ते स्थानदूष्याकृतिनामभेदात् अनेकसङ्ख्याः कतिचिच्च तेषान्निदर्शनार्थं गदतो निबोध दोषास्त्रयः स्वैः कुपितानिदानैः कुर्वन्ति शोफं शिरसः सुघोरम् अन्तर्गले घुर्घुरिकान्वितै च शालूकमुच्छ्वासनिरोधकारी गलस्य सन्धौ चिबुके गले च सदाहरागः श्वसनासु चोग्रः शोफो भृशार्तिस्तु बिडालिका स्याद् चेद्वलयीकृता सा स्यात्तालुविद्रध्यपि दाहराग पाकान्वितस्तालुनिसात्रिदोषात् जिह्वोपरिष्टादुपजिह्विका स्यात् कफादधस्तादधिजिह्विका च यो दन्तमांसेषु तु रक्तपित्तात् पाको भवेत् सोपकुशः प्रदिष्टः स्याद्दन्तविद्रध्यपि दन्तमांसे शोफः कफाच्छोणितसञ्चयोत्थः गलस्य पार्श्वे गलगण्ड एकः स्याद्गण्डमाला बहुभिस्तु गण्डैः
साध्याः स्मृताः पीनसपार्श्वशूलकासज्वरच्छर्दियुतास्त्वसाध्याः तेषां शिराकायशिरोविरेका धूमः पुराणस्य घृतस्य पानं स्याल्लङ्घनं वक्त्रभवेषु चापि प्रघर्षणं स्यात् कवलग्रहश्च अङ्गैकदेशेष्वनिलादिभिः स्यात् स्वरूपधारी स्फुरणः शिराभिः ग्रन्थिर्महान् मांसभवस्त्वनर्तिर्मेदो भवः स्निग्धतमश्चलश्च संशोधिते स्वेदितमश्मकाष्ठैः साङ्गुष्ठदण्डैर्विलयेदपक्वं विपाट्य चोद्धृत्यभिषक्सकोशं शस्त्रेण दग्ध्वा व्रणवच्चिकित्सेत् अदग्ध ईषत् परिशेषितश्च प्रयाति भूयोऽपि शनैर्विवृद्धिं तस्मादशेषः कुशलैः समन्ताच्छेद्यो भवेद्वीक्ष्य शरीरदेशान् शेषे कृते पाकवशेन शीर्यात् ततः क्षतोत्थः प्रसरेद्विसर्पः उपद्रवन्तं प्रविचार्य तज्ञस्तैर्भेषजैः पूर्वतरैर्यथोक्तैः निवारयेदादित एव यत्नाद्विधानवित् स्वस्वविधिं विधाय ततः क्रमेणास्य यथाविधानं व्रणं व्रणज्ञस्त्वरया चिकित्सेत् विवर्जयेत् कुक्षुदराश्रितञ्च तथा गले मर्मणि संश्रितञ्च स्थूलः खरश्चापि भवेद्विवर्ज्यो यश्चापि बालस्थविराबलानाम् ग्रन्थ्यर्बुदानां च यतो विशेषः प्रदेशहेत्वाकृतिदोषदूष्यैः ततश्चिकित्सेद्भिषगर्बुदानि विधानविद्ग्रन्थिचिकित्सितेन ताम्रासशूला पीडका भवेद्या सा चालजी नाम परिसृताग्रा शोफोक्षतश्चर्मनखान्तरे स्यान्मांसास्रदूषी वृषशीघ्रपाकः ज्वरान्विता वंक्षणकक्षजा या वर्तिर्निरर्तिः कठिनायता च विदारिका सा कफमारुताभ्यां तेषां यथा दोषमुपक्रमः स्यात् विस्रावणं पिण्डिकयोपनाहः पक्वेषु चैव व्रणवच्चिकित्सा विस्फोटकाः सर्वशरीरगास्तु स्फोटाः सरागज्वरतर्षयुक्ताः यज्ञोपवीतप्रतिमाः प्रभूताः पित्तानिलाभ्यां जनितास्तु कक्षाः याश्चापराः स्युः पीडकाः प्रकीर्णाः स्थूलाणुमध्या अपि पित्तजास्ताः क्षुद्रप्रमाणाः पीडकाः शरीरे सर्वाङ्गगाः सज्ज्वरदाः तृष्णाः कण्डूयुताः सारुचिसप्रसेका रोमान्तिकाः पित्तकफात् प्रदिष्टाः याः सर्वगात्रेषु मसूरमात्रा मसूरिकाः पित्तकफात् प्रदिष्टाः विसर्पशान्त्यै विहिता क्रिया या तान्तेषु कुष्ठे च हितां विदध्यात् ब्रध्नोनिलाद्यैर्वृषणे स्वलिङ्गैरन्त्रन्निरेति प्रविशेन्मुहुश्च मूत्रेण पूर्णं मृदुमेधसा चेत् स्निग्धं च विद्यात् कठिनं च शोथम् विरेचनाभ्यङ्गनिरूहलेपाः पक्वेषु चैव व्रणवच्चिकित्सा स्यान्मूत्रसेकः कफजं विपाट्य विशोध्य सीव्येद्व्रणवच्च पक्वम् कृम्यस्थिसूक्ष्मक्षणनव्यवाय प्रवाहणान्युत्कटकाश्वपृष्ठैः गुदस्य पार्श्वे पीडका भृशार्तिः पक्वप्रभिन्ना तु भगन्धरः स्यात् विरेचनै चैषणपाटनै च विशुद्धमार्गस्य च तैलदाहः स्यात्क्षारसूत्रेण सुपाचितेन छिन्नस्य चास्य व्रणवच्चिकित्सा
जङ्घासु पिण्डी प्रपदोपरिष्टात् स्याच्छ्लीपदं मांसकफास्रदोषात् सिराकफघ्नश्च विधिः समग्रस्तत्रेष्यते सर्षपलेपनैः च। मन्दास्तु पित्तप्रबलाः प्रदुष्टा दोषाः सुतीव्रं तनुरक्तपाकं कुर्वन्ति शोथैः ज्वरतर्षयुक्तं विसर्पणैः जालकगर्दभाख्यम् विलङ्घनं रक्तविमोक्षणैः च विरूक्षणं कायविशोधनैः च धात्रीप्रयोगाय शिशिरान् प्रदेहान् कुर्यात् सदा जालकगर्दभस्य। एवं विधांश्चाप्यपरान् परीक्ष्य शोथप्रकाराननिलादिलिङ्गैः शान्तिं नयेद्दोषहरैर्यथा स्वमालेपनच्छेदनभेददाहैः। प्रायोऽभिघातादनिलः सरक्तः शोथं सरागं प्रकरोति तत्र विसर्पनुन्मारुतरक्तनुच्च कार्यं विषघ्नं विषजे च कर्म। तत्र श्लोकः त्रिविधस्य दोषभेदात् सर्वार्धावयवगात्रभेदाच्च श्वयथोर्द्विविधस्य तथा लिङ्गानि चिकित्सितैः चोक्तम् इत्यग्निवेशकृते तन्त्रे अप्राप्ते दृढबलसम्पूरिते चिकित्सास्थाने श्वयथचिकित्सितं नाम 12 अध्यायः।